सात्विकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदर्भैर्मुखैर्व्यजतैर्मुक्तैर्पीयूषवर्षैः आनन्दीनमुनीया परिणतगदा शङ्खपाणिर्मुकुन्दः भूपालं यस्य नाभिर्यतसुरनिरश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोद्धौ मुखमतिगहनो यस्य वात्सल्यमब्धिः अन्तःस्थं यस्य विश्वं सुरनरकलगो भोगि गन्धर्वदैत्यैः चित्रं रघुरं यते तं त्रिभुवनभूषं विष्णुमीशं नमामि शान्ताकारं भुजगसेनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे दशमुखचक्रं सकलीचकुण्डलं सबीजवस्त्रं सरसीरुनेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुरश्यामम् आयताक्षम् अलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कृतवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ओम् विष्णुर्वषट्कारो भूतभव्यभवप्रभु भूतभूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहो पुण्यवान् केशवः पुरुषोत्तमः सर्वस्यवस्तानुभूतादिनिधिरन्यः सम्भवो भावनो भक्ता प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वरः अनादिनिधनो धाता विधाता गुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभु विश्वकर्मा मनुस्पष्टास्तविष्टस्तविरोधः अग्राजः कृष्णो लोहिताक्षं प्रदद्मनः प्रभूतश्रीवपुत्रामार्गविक्रं मङ्गलं परम् ईशानः प्राणः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो मानवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशरणं धर्म विश्वरेता प्रजाभवः अहसंवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्धिः सर्वादिरक्षितः वृषाकविमेयात्मा सर्वयोगविनिष्कृतः वसुर्वसुमया सत्यस्वमात्मा संहितः समः अमोघः पुण्डरीकाक्षो विश्वकर्मा वृषाकृतिः रुद्रो भौशिरा बभ्रुविश्वयोनि सुचित्रः अमृतस्याशिरस्तानुवरारोहो महातपः सर्वविद्वानिर्विश्वक्सेनो जनार्दनः वेदो वेदविदज्ञो वेदान्तो वेदविद्गविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्मुखश्चतुर्दशः चतुर्भुजः प्रागिष्णो ज्ञनो कनिष्ठो जगदादितः
पर्वा विशोदनः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः महेन्द्रो वसुतो वसु नैकरूपो बृहद्रूपस्थितिविस्तरप्रकाशनः ओजस्तेजो द्विजः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमुदांशोद्भवो मानुषशिखिन्दुसुरेश्वरः औषधं जगतस्यैवं सत्यधर्मपराक्रमः भूतभव्यभवन्नादः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदः गुरुः युगादिगुरुजुगावत्तो नैकमायो महाशनः अदृश्यो यत्तरूपश्च सहस्रजनन्दयेत् इष्टो विशिष्टश्चिष्टेष्टस्य खण्डीनंशोषः क्रोधनाक्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रहितः प्राणदो वासवानुजः अपानिधिरधिष्ठानः प्रमथः प्रतिष्ठितः स्कन्धस्कन्धधरो वीर्यो वरदो वायुवाहनः वासुदेवो